क्षहारं मणिवलयमनोज्ञैः पाणिपद्मैर्दधाना सितवसनललामा कुन्दमुक्ताभिरामा वसतु शशिनिभास्या वाचि वाग्देवतानः। पंचविंशतिवर्षेभ्यः पूर्वम् अस्मिन् शृङ्गगिरिक्षेत्रे समारब्धस्य राजीव गांधी परिसरनाम्ना व्यवह्रियमाणस्य अस्य संस्कृतविद्यालयस्य रजतमहोत्सवः अधुना प्रवर्तते इति नितरां मोदामहे। अस्य विद्यालयस्य आरम्भः कथं समभूत् इत्येतत् अस्मिन् मठीयप्रशासकेन स्वीयभाषणे निरूपितं वर्तते। शृङ्गगिरिक्षेत्रे बहोः कालात् वेदशास्त्रप्रचाराय प्रसाराय च संस्कृतपाठशाला एका प्रवर्तमाना वरीवर्ति। अस्मत्परमेष्ठिगुरुभिः प्रातस्मरणीयैः जगद्गुरु श्री सच्चिदानंद शिवाभिनव नृसिंहभारती महास्वामिभिः पंचविंशत्युत्तरशतवर्षेभ्यः प्राक् अस्मिन् क्षेत्रे सद्विद्या संजीवनी नाम्नी संस्कृत महापाठशाला समारब्धा। तस्याः पाठशालायाः एकमेव लक्ष्यं वेदशास्त्रयोः प्रचारः कर्तव्यः। किमर्थं वेदशास्त्राणामेव विषये भवताम् इयान् आग्रहः इति चेत्, यदि वेदशास्त्रप्रचारो न स्यात् तर्हि अस्माकं धर्मस्य स्वरूपं विज्ञातुमेव वयं नैव शक्नुमः। यतो हि धर्मस्य स्वरूपं वेदशास्त्रेभ्यः एव अवगन्तव्यं भवति। वेदशास्त्रेषु धर्मस्य स्वरूपं निहितं वर्तते। यदि शास्त्रस्य वा वेदस्य वा ज्ञानं नास्ति, सः धर्मं कथञ्चिदपि ज्ञातुं नैव शक्नुयात्। यदा धर्मस्य स्वरूपमेव न जानीयात् तदा तं कथम् अनुतिष्ठेत्? विना धर्मानुष्ठानं सुखं कथं लभेत? सर्वो हि लोकः आत्मनः सुखं कामयते। तादृशः कोऽपि पुरुषो नास्ति यः आत्मनः सुखं न कामयेत अथवा आत्मनो दुःखं वा कामयेत। स च सुखविषयकः अभिलाषः धर्माचरणेनैव सिद्धो भवति। विना धर्माचरणं सुखप्राप्तिः सुखप्रेप्सा नितराम् अनुचिता भवति, असाध्या च भवति। अतः धर्माचरणं विधातुं धर्मस्य ज्ञानमावश्यकम्। धर्मं च ज्ञातुं वेदशास्त्राणां परिचयः आवश्यकः। तदर्थम् एतेषां वेदशास्त्राणां प्रचारः अतितराम् अपेक्षित इति कृत्वा इयं पाठशाला अस्मन्मठे सपादशतवर्षेभ्यः प्राक् समारब्धा। अधुना लोकानां मनसि वैदेशिकी संस्कृतिः
స్వీయం మహిమానం అతితరాం ప్రాసారయత్. వైదేశిక్యా సంస్కృత్యా సమాకృష్టాః లోకాః విదేశీయానాం ఆచరణమేవ నితరాం యుక్తమితి భ్రమే నిమగ్నాః సంతి. వైదేశికాః యదాచరంతి తే యథా వా వాసో విన్యాసం విదధతి, తే యథా వా భుంజతే, యథా వా తే ఆలపంతి తదేవ యుక్తతరం ఇత్యయం భ్రమః అస్మాకం అస్మదీయానాం చేతస్సు సమాయాసీత్. తేన వాస్తవికీ ఆస్మాకీనా స్థితిః కీదృశీ ఇతీమం సర్వేపి వ్యస్మార్షుః. ఇయం చ దుస్థితిః సార్ధశతద్వయవర్షాణి ఆంగ్లేయానాం పరిపాలనే స్థితవతాం అస్మాకం మనసి ప్రాదురభూత్. తే ఆంగ్లేయాః యథా వా ఏతే భారతీయాః స్వీయం ధర్మం విస్మరేయుః, స్వీయాం సంస్కృతిం విస్మరేయుః, స్వీయాం సంస్కృతభాషాం వా విస్మరేయుః, తథా అస్మాభిః కార్యం కర్తవ్యం ఇతి రీత్యా తే బహు కార్యం వ్యధాసిషుః. అస్మాకం ఇమాం సంస్కృతభాషాం మృతభాషా ఇతి ప్రచారం వ్యధాసిషుః. యదా అస్యాః భాషాయాః విషయే లోకానాం శ్రద్ధా హ్రాసం గచ్ఛేత్ తదా కోపి ఇమాం భాషాం నాభ్యస్యేత్. తదా అస్యాః భాషాయాః అనభ్యాసే సతి వేదశాస్త్రాభ్యాసోపి లుప్తో భవేత్, సనాతనధర్మస్యాపి లోపో భవేత్. తదా సర్వేపి విదేశీయ సంస్కృతావేవ విచరేయుః ఇతి తే మత్వా సర్వప్రథమం సంస్కృతభాషాం మృతభాషేతి ప్రచార్య అస్మదీయానాం చేతస్సు కంచన భ్రమం ఉదభావయన్. తేన అస్మదీయాః మూర్ఖాః తదుక్తం సర్వం సత్యమితి మత్వా అస్మదీయాం భాషాం విస్మరంతః సంస్కృతభాషే శ్రద్ధాం నావహంతః సంస్కృతభాషాయాः అభ్యాసం అకుర్వంతః స్వీయం జీవనం యాపయంతః ఆసన్. తేన ఆంగ్లాః ఆత్మానం కృతార్థం మేనిరే. యదస్మాకం చికీర్షతం తత్సమభూత్. ఏతే సర్వేపి స్వీయాం సంస్కృతిం వ్యస్మార్షుః, స్వీయాం సంస్కృతభాషాంచ వ్యస్మార్షుః. అనేన వయం కృతార్థా అభూమ ఇది తే అమంసత. పరంతు భగవతః పరమేశ్వరస్య కృపయా పునరప్యస్మాకం భారతీయానాం మనస్సు సంస్కృతవిషయణి శ్రద్ధ అంకురితా సమభూత్. తాం శ్రద్ధాం అంకురయితుం, తాం శ్రద్ధాం సమభివర్ధయితుమేవ అస్మత్ పరమేష్ఠిగురు సదృశాః మహానుభావధౌరేయాః కాంశ్చిత్ ప్రయత్నాన్ వ్యధాసిషుః. తాదృశేష్వేవ ప్రయత్నేష్వన్యతమః శృంగేరి సంస్కృత పాఠశాలా సమారంభాది. తేనైవ పథా ప్రచలంతో వయం అస్యాః సంస్కృతభాషాయాः ప్రచారార్థం బహవః పథః అన్వసరామ. యథా సురసరస్వతీ సభాయాः ప్రతిష్టాపనం, తత్ర తత్ర సంస్కృత పాఠశాలానాం ప్రతిష్టాపనం, శాస్త్రసభానాం ఆయోజనం, శాస్త్రవిదుషాం సమ్మాననం, శాస్త్రాధ్యేతॄణాం ప్రోత్సాహనం ఇత్యాదయः ఉపక్రమాः అస్మాభిः
विहिताः यत् प्रभावेण अधुना तत्र तत्र संस्कृतविदुषः वयं द्रष्टुं प्रभवामः। संस्कृते उत्साहशालिनः अन्ते वसतो द्रष्टुं प्रभवामः। एवं शास्त्रविषये वेदविषये च श्रद्धावतः आस्तिकानपि द्रष्टुं प्रभवामः। अधुना सन्ति बहवः आस्तिकाः ये स्वयं संस्कृतं वा वेदं वा अजानन्तोपि तत्र महतीं श्रद्धाम् आवहन्तः संस्कृतप्रचारे साहाय्यकं कर्तुम् अहमहमिकया उपतिष्ठन्ति। अतः एतादृशसंस्कृतप्रचाराय अस्माभिः विधीयमानेषु प्रयत्नेषु अस्य संस्कृतविद्यापीठस्य शृङ्गगिरौ वर्तमानस्य स्थापनमपि अन्यतममासीत्। यदा पूर्वप्रधानी अस्मान् द्रष्टुं शृङ्गगिरिं समायासीत् तदा तत्सन्निधौ विषयोऽयम् अस्माभिः प्रास्तूयत। स च महत्या श्रद्धया अस्माकं मनसि वर्तमानमिमं सङ्कल्पं नितराम् अन्वमोदिष्ट यथा वा अयं सङ्कल्पः फलेग्रहिर्भूयात् तथा यतिष्ये इति प्रतिज्ञासीत्। तदीया प्रतिज्ञा पफाल अस्य च विद्यापीठस्य स्थापनम् अभूत्। इदमेव अस्माकं मनसः नितरां प्रमोदं जनयति। भगवती शारदा अस्मासु नितराम् अनुग्रहवती समजनीति मनसः तृप्तिः समजायत। विद्यापीठस्य स्थापनं तु अभूत्, परन्तु अत्र अध्यापकाः कीदृशा भवेयुः, कथं वा अध्ययनम् अत्र भवेत् इति पुनः मनसि काचित् चिन्ता अस्माकं समुदभूत्। सापि चिन्ता भगवत्याः कृपया न्यवारि। न्याये वेदान्ते व्याकरणे मीमांसायां च निष्णाताः विपश्चितः अत्र न्ययुज्यन्त। यादृशान् विदुषः अन्यत्र विद्यापीठेषु द्रष्टुं वयं न पारयामः। तादृशा विद्वांसः अत्र अध्यापननिरता इत्यपि भगवत्याः शारदायाः कृपाविशेष इत्येव वयं मन्यामहे। अत्र अधीयानाः छात्रा अपि महता उत्साहेन महत्या श्रद्धया अधीयते। तदप्यस्माभिः साक्षात्कृतं। सर्वस्याप्यस्य निदानं भगवत्याः शारदायाः कृपा इत्यत्र न कस्यापि संशयलेशः। अस्याः सुरभारत्याः प्रचारः सर्वेषामप्यस्माकं कर्तव्येषु नितरां मुख्यभूतः इति अस्माभिः सर्वैरप्याकलनीयम्। सर्वस्याप्येकैकं कर्तव्यं भवति, परन्तु सर्वेषां मिलित्वा एकं कर्तव्यमस्ति अस्याः स्वरभाषाय स्वरसरस्वत्याः प्रचारः इति। अतः अस्मात् कर्तव्यात् न कोऽपि कदापि विचलितो मा भूत्। कीदृशा वा क्लेशाः समुपनमन्तु, तथापि इदं कर्तव्यं तु मया अवश्यं क्रियेतैव, कर्तव्यमहम् अवश्यं पालयिष्याम्येव इत्येषा सुदृढा बुद्धिः सर्वस्यापि मनसि समायातु इत्येव मम आकाङ्क्षा। बहवः लोकाः शास्त्राणाम् अध्ययने किं प्रयोजनम् इति संशेरते, परन्तु एकैकस्यापि शास्त्रस्य अध्ययने तत्र कियन्तो विषयाः सन्ति। अस्माकं जीवनं सार्थकीकर्तुं कति पन्थानः शास्त्रेषु उपदिष्टाः इति इमं विषयम् अधीतशास्त्र
तत्र एव अवगन्तुं पारयति, अनधीतशास्त्रस्तु तन्नावगन्तुं पारयति। अतः शास्त्राणाम् अवगत्य जीवनस्य समीचीनतया यापनस्य पन्था अपि अस्माभिः सम्यक् ज्ञातुं शक्यते। सर्वस्यापि जीवनस्य अन्तिमं लक्ष्यं वर्तते मोक्षप्राप्तिः। मोक्षप्राप्त्यैव जीवनं सार्थकं भवति। अन्यथा पुनः पुनः अस्मिन् जननमरणप्रवाहे अस्माभिः मग्नैः उन्मग्नैः भाव्यमेव। यावत्पर्यन्तम् एतज्जननमरणप्रवाहात् बहिर्वयं नागच्छामः तावत्पर्यन्तम् अस्माभिः सुखलेशो नास्ति, न भवति। अस्माज्जननमरणप्रवाहात् बहिः कदा आगच्छेमेति चेत् शास्त्रेषु उक्तः यः साधनमार्गः तस्य अनुसरणेनैव अस्माभिः अस्माज्जननमरणप्रवाहात् बहिरागन्तुं शक्यते। स च मार्गः शास्त्रेणैव प्रदर्शितः, शास्त्रेणैव प्रदर्श्यते, स एव च अस्माभिरनुष्ठेयो भवति। अतः तदर्थं शास्त्राणाम् अभ्यासः सर्वेषाम् अस्माकम् अनिवार्यो वर्तते। अनया धिया एतानि शास्त्राणि अस्माभिः अभ्यस्यन्ते, तत्रत्यस्य सारस्य ग्रहणं कृत्वा तत्र उपदिष्टान् उपायान् अनुष्ठाय जीवनस्य सार्थक्यं विधीयते। अतः सर्वस्याप्यस्माकम् अभ्युदयस्य मूलभूतम् इदं शास्त्रम्, इयं भाषा, संस्कृतभाषा। अतः संस्कृतभाषायाः अध्ययनं, वेदशास्त्राणां च अभ्यासः अस्माकमेव श्रेयसे अवकल्पते। अस्माकं श्रेयः अस्माभिरेव खलु साधनीयं, नान्यः कोऽपि अस्मच्छ्रेयसः साधकः स्यात्। अस्मच्छ्रेयः अस्माभिरेव साधनीयमिति चेत् तदर्थं संस्कृतभाषायाः शास्त्राणां च अभ्यासः अवश्यं कर्तव्यः। तदर्थम् इदं विद्यापीठं समारब्धम्। अस्य 25 वर्षाणि व्यत्यगुः। 26 वर्षे विद्यापीठमिदं पदं निदधाति। इत्थमेव अस्य विद्यापीठस्य इतः 25 वर्षोत्तरं स्वर्णोत्सवो भविष्यति, तथैव 100 वर्षोत्तरं शतमानोत्सवोऽपि भविष्यति। यद्यपि तादृशेषु उत्सवेषु वयं भागं कर्तुं न शक्ष्यामहे, तथापि ते उत्सवास्तु अवश्यं भविष्यन्ति इति विश्वासस्तु अस्माकमस्त्येव। भगवती शारदा युष्मान् सर्वानपि श्रेयः परम्परया समायोजयतु इति भगवतीं प्रार्थये। एतादृश रजतमहोत्सवस्य प्रवर्तने बहवः महत्या श्रद्धया अत्र स्वीयं कर्तव्यं निर्वहन् तेभ्यः सर्वेभ्योऽपि आशीराशिं प्रयुञ्जे। अस्माकं कर्नाटकराज्यस्य राज्यपालः सहृदयाग्रेसरः वजुभाईवाला महोदयः अत्र आगत्य स्वीयं भावम् अत्र समुपस्थापयत्, यस्य श्रवणेन अस्माकं महान् प्रमोदः समजनि। अस्माकं भारतीयसंस्कृतौ अस्मदीयसंस्कृतभाषायां च तस्य वर्तमाना श्रद्धा नितरां श्लाघनीया वर्तते। तदर्थं तस्मै विशिष्टा आशिषः प्रयुञ्जे। एवमेव अस्माकं संसत्सदस्य, अस्माकं शृङ्गगिरिक्षेत्रीयशासकः, कर्नाटकवित्तकोशस्य महाप्रबन्धकः इत्येवं बहवः अत्र समागत्य संस्कृतविषयिणीं स्वीयां श्रद्धाम् अत्र प्राचीकटन्। तेभ्यः सर्वेभ्योऽपि मदीया आशिषः। अस्य संस्थानस्य कुलपतिः परमेश्वरनारायणभट्टः, अस्य विद्यापीठस्य प्राचार्यः सच्चिदानन्दवल्पश्च महत्या श्रद्धया कार्यमिदं निर्वहताम्। अतस्ताभ्यामपि आशिषः प्रयुञ्जानः।
अत्र उपस्थितान् सर्वानपि भगवती शारदा श्रेयः परम्परया सर्वदा समनुगृह्णात्विति तामेव पुनः सम्प्रार्थ्य भवद्भ्यः सर्वेभ्योऽपि आशीराशिं प्रयुज्य भाषणमत्र उपसंहरामि.